कन्दिकलशद्गशा गुरुविन्दमणिश्रेणी घनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिगस्थलशोभिता मुखचन्द्रकलङ्गाभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवागचलन्मीनाबलोचना ताराकान्तितिरस्कारी नाशापरणपासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताडङ्गयुकलीभूततपनोडुबमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बष्टिन्यक्कारिरदनश्च तां शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वलां कर्पूरवीडिकामोदसमाकर्षिदिगन्तरा निजसल्लाभमाधुर्य विनिर्भत्सितकच्छपी मन्दस्मितप्रभापूर।